नमो नमः सुहृदः। अद्य पिङन्तप्रकरणे षड्विंशे पाठे भवतां समेषां स्वागतम् अस्ति। यः आनिलोट इति णत्वप्रकरणस्थं सूत्रं वार्तिकद्वयसहितं व्याख्यातम् उदाहरणानि च स्पष्टीकृतानि यथा प्रभवाणि इत्यत्र प्र इति उपसर्गस्थात् रेफ रूपात् निमित्तात् परस्य भवानी इति तिङन्ते पदे आनि इति नकारस्य णत्वं भवति आनिलोट इति सूत्रेण। दुर्भवानी इत्यत्र न भवति यतोहि तत्र दुरः उपसर्गसंज्ञा निषिद्धा वार्तिककारेण। दुरः षत्वणत्वयोः उपसर्गत्व प्रतिषेधो वक्तव्यः इति वार्तिकेन। अंतर्भवाणि इत्यत्र च अंतर्शब्दस्य णत्वे कार्ये विधातव्ये उपसर्गसंज्ञा विहिता वार्तिकेन। अंतः शब्दस्याङ्की विधि णत्वे उपसर्गत्वं वाच्यम् इति वार्तिकेन। इदानीं णत्वप्रकरणे एव एकम् अन्यत् सूत्रं यदत्र उद्धृतं तद् व्याख्यातव्यम्। तदस्ति शेषे विभाषा कखादावशान्त उपदेशे। अनेन सूत्रेण नेह उपसर्गस्य नकारस्य स्थाने णत्वं विधीयते। एतस्मात् सूत्रात् पूर्वं सूत्रं वर्तते नेर्गद नद पत पद घूमास्यति हन्ति याति वाति पसाति याति वाति द्राति पसाति वपति वहति शाम्यति चिनोति देग्धिषु च। तेन सूत्रेण नेह नकारस्य णत्वं भवति। गदादिषु धातुषु परेषु सत्सु उपसर्गस्थात् निमित्तात् रेफषकार रूपात् परस्य नेह नकारस्य णत्वं भवति गदादिषु परेषु। तदनन्तरम् इदं सूत्रं वर्तते शेषे विभाषा कखादावशान्त उपदेशे इति। अनेन सूत्रेण नेह नकारस्य णत्वं विकल्पेन विधीयते। कुत्र? यत्र गदादि भिन्नाः धातवः परे स्युः। ते च धातवः कादयः न स्युः खादयः न स्युः शान्ताश्च न स्युः। तत्र तादृशे प्रयोगे उपसर्गस्थात् निमित्तात् परस्य नेरणस्य णत्वं विकल्पेन भवति। कथम अयम् अर्थो जायते? विचार्यताम्। सूत्रेऽस्मिन् शेषे इति सप्तम्येकवचनान्तं पदं विभाषा इति प्रथमैकवचनान्तम् अकखादौ सप्तम्येकवचनान्तम् अशान्ते सप्तम्येकवचनान्तम् उपदेशे सप्तम्येकवचनान्तं पदमस्ति। पूर्वसूत्रात् निर्गद नद इत्यस्मात् नेहि इति पदं षष्ठ्यन्तम् अनुवर्तनीयम्। किंच रसाभ्यां नोणः इति सूत्रात् समानपदे इति पदं विहाय अन्यानि पदानि रसाभ्याम् इति नः इति
णः इति एतानि त्रीणि पदानि अनुवर्तनीयानि। एवं च अस्य सूत्रस्य अर्थः फलति। प्रथमं शेष पदार्थः विचारणीयः। शेषः कः? उक्तात् अन्यः शेषो भवति। उक्तः कः? गदादिः धातुः। गदनदादयः धातवः उक्ताः पूर्वस्मिन् सूत्रे। येषु धातुषु परतः उपसर्गस्थात् निमित्तात् परस्य नेर्णस्य णत्वं भवति। उक्ताः ये गदनदादयः तेभ्यो भिन्नाः ये धातवः ते धातवः अत्र शेष पदार्थाः। शेष शब्दस्य अत्र अर्थो जातः गदनदादि भिन्नः शेषे अर्थात गदनदादेः अन्यस्मिन् धातौ। स च धातुः अकखादिः स्यात्। कश्च खश्च इति कखौ कखौ आदि यस्य स कखादिः न कखादिः इति अकखादिः तस्मिन् अकखादौ। अर्थात कादि भिन्ने खादि भिन्ने च। कखौ शब्दे द्वन्द्वो वर्तते। तदनन्तरं कखौ इत्यस्य पदस्य आदि शब्देन सह बहुव्रीहिः अस्ति। कखौ आदि आदिश्च आदिश्च आदि कखौ आदि यस्य स कखादिः। तत्र द्वन्द्व घटकस्य प्रत्येकस्य प्रत्येक शब्दस्य आदि पदार्थे अन्वयः। अतः कखादिः इत्यस्य अर्थः कादिः खादिश्च। पुनः कखादि शब्दस्य नया सह समासः न कखादिः इति अकखादिः। अत्रापि नयः कादि शब्देनापि अन्वयः खादि शब्देनापि अन्वयः। अकखादिः अर्थात कादि भिन्नः खादि भिन्नश्च। एवं च अकखादौ इत्यस्य अर्थो जातः कादि भिन्ने खादि भिन्ने शेषे गदनदादेः अन्यस्मिन् धातौ। किंच अशान्ते इत्यपि वर्तते। शः अन्तः यस्य स शान्तः न शान्तः इति अशान्तः तस्मिन् अशान्ते षकारान्त भिन्ने। यह धातुः गदनदादि भिन्नः स्यात्। यश्च धातुः ककारादि भिन्नः स्यात्। यश्च धातुः खकारादि भिन्नः स्यात्। यश्च धातुः षकारान्त भिन्नः स्यात्। तादृशे धातौ परतः किं भवति? उपसर्गस्तात् निमित्तात् परस्य नेः नस्य णत्वं भवति। उपसर्गाद समासेपि णोपदेशस्य इति सूत्रात् उपसर्गात् इति पदम् अत्रापि तथैव अनुवर्तनीयं यथा आनिलोट इत्यत्र अनुवृत्तम्। उपसर्ग शब्दस्य च लक्षणया उपसर्गस्थः अर्थः कार्यः। तेन अर्थो भवति उपसर्गस्थं यन्निमित्तं रेफषकारात्मकं तस्मात् परस्य नेहनस्य णत्वं भवति। कुत्र भवति? तो गदनदादेः भिन्ने कादि भिन्ने खादि भिन्ने शांत भिन्ने च धातौ परतः। अतः एव वृत्तौ लिखितम् उपदेशे अकखादौ अशान्ते इत्याभ्यां पदाभ्यां सह उपदेशे इति पदस्यापि अन्वयो विधातव्यः। धातुः ककारादिः न स्यात्। कुत्र? उपदेशावस्थायाम् उपदेशे। धातु पाठे यत्र धातूनाम् उपदेशः अस्ति तत्र उपदिष्टो धातुः ककारादिः न स्यात्। प्रयोग देशे
यद्यपि स धातु ककारादि अस्ति तथापि न दोषः। उपदेशावस्थायां ककारादि न स्यात्, उपदेशावस्थायां खकारादि न स्यात्, उपदेशावस्थायामेव षकारान्तो न स्यात्। उपदेशे इत्यस्य अन्वयः अकखादौ इति पदेनापि वर्तते अशान्ते इति पदेनापि वर्तते। अतः अर्थो भवति उपदेशे कादिखादि भिन्ने उपदेशे शांत भिन्ने तादृशे गदनदादेः अन्यस्मिन् धातौ परतः निर्नस्यणत्वं भवति। उपदेशे कादिखादि शांत वर्जे उपदेशे यो धातुः कादिः न स्यात् यो धातुः खादिः न स्यात् यो धातुः शांतो न स्यात् तादृशे गदनदादेः अन्यस्मिन् शेष पदार्थोऽयं शेषः अर्थात् गदनदादेः भिन्नः तस्मिन् शेषे अर्थात् गदनदादेः अन्यस्मिन् धातौ परे किं भवति तो उपसर्गात् अर्थात् उपसर्गस्थात् निमित्तात् रेफ शकार रूपात् परस्य नेः नकारस्य नीति यः उपसर्गः तस्य अवयवो यः नकारः तस्य नकारस्य णत्वं नकारादेशः वा विभाषया विकल्पेन भवति। अर्थः स्पष्टो जातः अस्य सूत्रस्य। निर्गत सूत्रेण गदादिषु धातुषु परतः निर्नकारस्य णत्वं भवति नित्यम्। उपसर्गस्थात् निमित्तात् परस्य निर्नकारस्य णत्वं नित्यं भवति। अनेन सूत्रेण णत्वं विकल्पेन क्रियते। कुत्र? गदनदादेः भिन्ने कादिखादि भिन्ने शांत भिन्ने धातौ परतः। उदाहरणं प्रणिभवति प्रणिभवति भवति इत्यत्र प्र नि एतयोः उपसर्गयोः योगे कृते उपसर्गयोगः अव्यवहित पूर्व एव भवति इति उक्तमेव ते प्राक् धातोः इत्यनेन। प्र नि अनयोः उपसर्गयोः योगे रूपं भवति प्रनिभवति। अत्र निर्गद इति सूत्रेण णत्वं प्राप्तं नास्ति यतो हि नेह परः गदादयः ये धातवः तत्र परिगणिताः सन्ति तेषु धातुषु परिगणितः कोऽपि धातुः अत्र नास्ति तद् भिन्नः धातुः अस्ति। कः धातुः अस्ति? भू इति धातुः अस्ति। भू धातुः गदनदादि भिन्नः अस्ति। भू धातुः कादि भिन्नः अस्ति। उपदेशे ककारादिः नास्ति अपि तु भकारादिः अस्ति। भू धातुः खादि भिन्नः अस्ति। भू धातुः शांत भिन्नः अस्ति। अतः सर्वोऽपि अर्थः अत्र भू धातौ घटितः। गदनदादेः भिन्नः अयम् अर्थोऽपि घटितः। कादि भिन्नः खादि भिन्नः अयम् अर्थोऽपि घटितः। शांत भिन्नः अयमपि अर्थो घटितः। तादृशे भू धातौ परतः उपसर्गः यः प्र इति तत्स्थं यत् निमित्तं रेफः तस्मात् परस्य नेः इति उपसर्गस्य नकारस्य मध्ये अकारस्य व्यवधानम् अस्ति। सः अकारः अट् वर्तते। अडादीनां व्यवधाने भवति णत्व कार्यम् अट्कुब्बाङ् व्यवायपि इति सर्वस्मिन् णत्व प्रकरणे योजनीयम्। तेन विकल्पेन विभाषया अत्र नकारस्य णत्वं भवति। णत्वे कृते रूपं भवति प्रणिभवति। णत्वाभावे प्रणिभवति इति उभयं रूपं साधु संजायते। प्रणिभवति प्रणिभवति। अत्र पंक्तिरस्ति इह उपसर्गाणाम् असमस्तत्वेपि संहिता नित्या। इदं नाशंकनीयं यत्र
अणत्व प्रकरणम संहितायाम इत्यधिकारे वर्तते। संहितायाम सत्याम तदधिकारे विहितानि संधिकार्याणि भवन्ति, संहितायाम असत्याम न भवन्ति। संहितायाम इत्यधिकृत्य संधयः उक्ताः सन्ति। तस्मिन्नेव प्रकरणे संहितायाम इत्यधिकारे एव इदम् अणत्व प्रकरणम् अपि अस्ति। अतः अणत्वम् अपि तदा भविष्यति यदा संहिता स्यात्, विवक्षिता स्यात्। तस्याः संहितायाः अविवक्षायां तु अणत्वं नैव भविष्यति। अतः रूपद्वयं तु संहितायाः विवक्षया अविवक्षया च सिद्धमेव। संहितायां सत्याम् अणत्वं, संहितायाः अभावे अणत्वाभावः। अतः प्रणिभवति प्रणिभवति इति रूपद्वयं तु सिद्धमेव। अतः सूत्रे विभाषा ग्रहणं किमर्थम् इदम् आशंकितुं शक्यते। इयम् आशंका कस्यचित् स्यात्। सूत्रेऽस्मिन् विभाषा पदम् अनर्थकम् अनावश्यकम्। विभाषा पदाभावेपि रूपद्वयं सिद्धम् एव, संहितायाः विवक्षया अविवक्षया च। तस्य प्रश्नस्य तस्याः आशंकायाः समाधानम् अनया पंक्त्या क्रियते। इह उपसर्गाणाम् असमस्तत्वेपि संहिता नित्या। प्रणिभवति इत्यत्र संहिता विवक्षाधीना नास्ति। एवं वक्तुं न शक्यते यत् संहितायां सत्याम् अणत्वं भविष्यति, संहितायाम् असत्याम् अणत्वं न भविष्यति। यतो हि अत्र संहिता नित्या वर्तते। कथं नित्या वर्तते? वयं जानीमः यत् समासे संहिता नित्या अस्ति। अयं तु समासो नास्ति। प्र इति पृथक् पदं, नि इति पृथक् पदं, भवति इति पृथक् पदम्। त्रयाणां पदानां समवायः अस्ति। अतः अत्र संहिता नित्या कथं स्यात्? तत्र उच्यते इह प्रणिभवति प्रणिभवति इति प्रयोगे उपसर्गाणाम् असमस्तत्वेपि, यद्यपि प्र इत्यस्य उपसर्गस्य, नि इत्यस्य उपसर्गस्य, भवति इत्यनेन सह समासो नास्ति। समासो नास्ति इति सत्यम्। तथापि समासाभावेपि अत्र संहिता नित्यैव वर्तते। कथं नित्या वर्तते? तत्र भर्तृहरि पादेन उक्ताया कारिका, सा कारिका ग्रंथकृता अत्र उद्ध्रियते। तदुक्तम् उक्तम् आचार्येण भर्तृहरिणा उक्तम्। किमुक्तम्? संहितैकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे वाक्ये तु सा विवक्षामपेक्षते। सा संहिता वाक्ये विवक्षाम अपेक्षते, विवक्षाधीना भवति। वक्तुः विवक्षा अस्ति तर्हि संहिता भवति, वक्तुर्विवक्षा नास्ति तर्हि संहिता न भवति। संहितायां संधिर्भवति, संहितायाः अभावे संधिर् न भवति। इयं व्यवस्था कुत्र वर्तते? वाक्ये। पदानां समूहे, पद समुदायात्मके वाक्ये। किंतु एक पदे संहिता नित्यै भवति। संहितैक पदे नित्या, संहिता एक पदे नित्या भवति, तत्र विवक्षा नास्ति। अतएव तत्र संधिर्नित्यो भवति। एक पदे, एक पदे अखंडे पदे समासोपि पदम एकम भवति,
किन्तु समासग्रहणं पृथक् वर्तते नित्या समासे इति। अतः अत्र पदशब्देन अखण्ड पदं ग्राह्यम्। एक पदे एकस्मिन् अखण्डे पदे यत्र पदान्तर्गतं पदं नास्ति तादृशे अखण्डे पदे यथा हरये विष्णवे नायकः पावकः एचोयवायावः इति सूत्र से यानि उदाहरणानि भवति भवतः भवन्ति इत्यादीनि एचोयवायावः सूत्र से उदाहरणानि सन्ति। हरे ए हरे इत्यत्र रेफोत्तरवर्तिनः एकारस्य स्थाने एचोयवायावः इत्यनेन अयादेशो भवति। विष्णवे इत्यत्र विष्णु इति ओकारस्य अवादेशो भवति। नायकः नै अक इत्यत्र ऐकारस्य अयादेशो भवति। पावकः पौ अक इत्यत्र उकारस्य आवादेशो भवति। तो अयं संधिः नित्यः अस्ति यतोहि हरये विष्णवे नायकः पावकः इति अखण्डम् एकं पदं वर्तते। अतः तत्र संहितायाः अविवक्षा न वक्तुं शक्यते। संहितायाः अविवक्षायां हरे ए एवमेव रूपं स्यात् इति तु न वक्तव्यं न बोद्धव्यं। तत्र संहितायाः नित्यत्वात् संधिः नित्यः। अतः अयादिषु आदेशेषु कृतेषु हरये विष्णवे नायकः पावकः इति रूपं भवति। तो यथा एक पदे अखण्डे पदे संहिता नित्या तथैव नित्या धातूपसर्गयोः धातुश्च उपसर्गश्च धातूपसर्गौ तयोः धातूपसर्गयोः यः संधिः सः अपि नित्यः संहितायाः नित्यत्वात्। प्रेजते उपोषति अत्र विकल्पेन भवति पररूपं। प्रएजते प्रेजते अत्र पररूपं विकल्पेन भवति नित्यो वा भवति नित्यं वा भवति पररूपं नित्यमेव भवति विकल्पो नास्ति। यतोहि अत्रापि संहिता नित्या वर्तते। यद्यपि इदम् एक पदं नास्ति। प्र इति पृथक् पदं सुबन्तं यजते इति तिङन्तं पृथक् पदम्। उप इति सुबन्तं पदम् ओषति इति तिङन्तं पदम्। पदद्वयं वर्तते उभयोः प्रयोगयोः। तथापि अत्र संहिता नित्या। कुतः? धातु उपसर्ग कार्यत्वात्। एजते अत्र एज इति धातुः। उपोषति इत्यत्र ओष इति कृतगुणो धातुः। उषदाहे धातोः उषः उकारस्य पुगन्त लघुपद गुणे ओष इति रूपं जायते। ओष इति धातुः। प्रेजते इत्यत्र प्र इति उपसर्गः। उपोषति इत्यत्र उप इति उपसर्गः। प्रएजते इत्यत्र प्र इत्यस्य अकारस्य एजते इति एकारस्य एङि पररूपम् इति पररूपं नित्यमेव भवति। एकारः प्रेजते इति रूपं जायते। एवं उपोषति इत्यत्र उप इति अकारस्य ओषति इति ओकारस्य उभयोः स्थाने पररूपम् ओकारः एकादेशः नित्य एव भवति। कुतः? संहितायाः नित्यत्वात्। धातु उपसर्गयोः संहिता नित्या भवति। एवमेव नित्या समासे समासे अपि संहिता नित्या भवति। समासे पदान्तर्गतं पदद्वयं भवति। पूर्वपदम् उत्तरपदं च। अतएव तस्य पृथक् ग्रहणं कृतम्। इको यणचि यण भवति। इकः स्थाने उदाहरणानि सन्ति। शुद्ध्युपास्यः मध्वरिः धात्रंशः लाकृतिः। सर्वत्र समासः अस्ति। सुधि उपास्यः मधु अरिः धात्री अंशः द्रि
आकृति सर्वेषु उदाहरणेषु समासः अस्ति। समासेपि संहिता नित्या भवति। संहितायाः नित्यत्वात् अत्र यणसन्धिः नित्यः अस्ति, विकल्पो नास्ति। तथैव अत्रापि प्रनि एतौ उपसर्गौ स्तः भवति इति तिङन्तं पदम् अस्ति। तत्र भू इति धातुः वर्तते। अतः अत्र शेषे विभाषा कखादा वशान्त उपदेशे इति सूत्रेण यत् णत्वं प्राप्तं तण्णत्वं धातुपसर्ग निमित्तकम्। अत्र धातुः अपि निमित्तम् उपसर्गोऽपि निमित्तम्। स्थाने अपि उपसर्गः मध्ये निः नेः नकारः स्थानी वर्तते। पूर्व निमित्तं प्र इति उपसर्गः वर्तते। उत्तर निमित्तं भू इति धातुः वर्तते। अत्र यत् णत्वं प्राप्तम् अस्ति तत् धातुपसर्ग निमित्तकम् अस्ति। धातुपसर्गयोः कार्यम् अस्ति। अतः अत्र संहिता नित्या वर्तते। संहितायाः नित्यत्वात् णत्वं नित्यं स्यात्, विभाषया न स्यात्। अतः विकल्पार्थं सूत्रे विभाषा पदम् आवश्यकम् इति भर्तृहरिकारिकोद्धरण पूर्वकं व्याख्यातम्। संहितैक पदे नित्या नित्या धातुपसर्गयोः नित्या समासे। वाक्ये तु सा विवक्षाम् अपेक्षते। यत्र वाक्यमस्ति समासो नास्ति, अखण्डं पदं नास्ति, एकं यत्र पदानां चयः समवायः अस्ति तत्र भवति संहिता विवक्षाधीना। वक्तुः विवक्षा अस्ति तर्हि संहिता भवति। संहितायां सत्यां संहितायाम् इत्यधिकारे विहितानि कार्याणि भवन्ति। असंहितायाः अविवक्षायां तानि कार्याणि न भवन्ति। हरे अव इदं वाक्यम् अस्ति। हरे इति संबोधनान्तं पदं, सुबन्तम् अव इति तिङन्तं, तयोः समुदायः हरे अव अत्र विवक्षाधीना भवितुम् अर्हति। येनः पदान्तादति इति पूर्वरूपं भवति संहितायां सत्यां, संहितायाः अभावे न भवति इति। सत्ताद्यर्थ निर्देशश्च उपलक्षणम्। धातुपाठे धातूनाम् अर्थाः अपि निर्दिष्टाः सन्ति। यद्यपि सर्वेषां धातूनां ते सर्वेप्यर्थाः भगवता सूत्रकारेण स्वयं न निर्दिष्टाः सन्ति। केषाञ्चित् धातूनाम् अर्थाः निर्दिष्टाः सन्ति, अन्येषां तदनन्तरं तैस्तैः आचार्यैः अर्थाः निर्दिष्टाः उपदिष्टाः सन्ति। ये अर्थाः येषां धातूनां निर्दिष्टाः सन्ति ते एव अर्थाः भवन्ति तेषां तेषां धातूनाम् इति न मन्तव्यम्। अपितु निर्दिष्टः यः अर्थः सः उपलक्षणम्, निदर्शनमात्रम्, उदाहरणमात्रम्। धातूनाम् अन्येपि अर्थाः भवन्ति, अनेकार्थाः धातवो भवन्ति। धातोः एकः निर्दिष्टः एव अर्थः अस्ति इति न, अपितु तद्भिन्नाः अन्ये अपि अर्थाः धातूनां भवन्ति। किमत्र प्रमाणम्? निर्दिष्टात् अर्थात् भिन्नः अपि अर्थः धातोः भवति इति यद् उच्यते तत्र प्रमाणं किम्? प्रमाणरूपेण उच्यते ग्रन्थकारेण यागात् स्वर्गो भवति इत्यादौ उत्पद्यते इत्याद्यर्थात्। वाक्यमस्ति यागात् स्वर्गो भवति। अत्र भवति इत्यस्य अर्थः जायते, उत्पद्यते।
प्राप्यते। यागः स्वर्ग प्राप्तौ निमित्तम् अस्ति। यागात् निमित्तात् स्वर्गस्य फलस्य प्राप्तिर्भवति। अत्र भवति इत्यस्य अर्थः प्राप्तिरूपा, उत्पत्तिरूपा। यजमानस्य कृते उत्पत्तिः भवति, प्राप्तिः उत्पत्तिः। धातुः स एव भवति इत्यत्र भूधातुः, परन्तु अत्र भूधातुः सत्तार्थको नास्ति, अपितु उत्पत्त्यर्थको वर्तते। अतः ज्ञायते यत् धातवः अनेकार्थकाः भवन्ति। धातुपाठे यः अर्थः निर्दिष्टः सः तु उपलक्षण विधया। यदि धातोः एव तेते अर्थाः सन्ति तर्हि धातुना सह तत्तद् भिन्न भिन्नार्थ निर्देशाय उपसर्ग प्रयोगः किमर्थं क्रियते? अस्माभिस्तु अनुभूयते यत् अन्यस्य अर्थस्य निदर्शनाय धातुना सह सह अन्यः उपसर्गः प्रयोक्तव्यो भवति। भिन्न भिन्नैः उपसर्गैः सह प्रयुज्यमानः धातुः भिन्न भिन्नार्थको भवति इति व्यवहारे अनुभूयते। यदि धातोः एव सर्वे तेते अर्थाः सन्ति तर्हि तु उपसर्गाणां प्रयोगस्य आवश्यकता नास्ति। विनैव उपसर्गं धातुः सर्वान् तान् अर्थान् बोधयितुं शक्नुयात् इति प्रश्नः उपस्थितो भवति। तस्य प्रश्नस्य समाधानं क्रियते उपसर्गास्तु अर्थविशेषस्य द्योतकाः। आम्, धातोः एव सर्वे अर्थाः सन्ति, परन्तु तान् सर्वान् अर्थान् ज्ञातुं विशेषज्ञः एव प्रभवति, न तु सामान्यज्ञः। सामान्य बुद्धिः जनः ज्ञातुं समर्थो न भवति कुत्र कस्य धातोः कः विशेषः अर्थः अस्ति। तं विशेषम् अर्थं द्योतयति, प्रकाशयति, ज्ञापयति, बोधयति कः? उपसर्गः। उपसर्ग योगे तस्य धातोः तद् विशेषस्य अर्थस्य ज्ञानं सुकरं भवति सर्वेषां कृते। उपसर्गाः तेषां अर्थानां द्योतकाः भवन्ति, ज्ञापकाः भवन्ति, येन सर्वेपि सामान्य बुद्धयोपि जनाः तान् अर्थान् ज्ञातुं समर्थाः भवन्ति। उपसर्गास्तु अर्थविशेषस्य द्योतकाः सन्ति, प्रकाशकाः सन्ति, ज्ञापकाः सन्ति। यथा प्रभवति, पराभवति, संभवति, अनुभवति, अभिभवति, उद्भवति। येषु प्रयोग परिभवति, अग्रे परिभवति वर्तते। परिभवति इत्यादौ विलक्षणार्थावगते। उक्तेषु प्रयोगेषु सर्वत्र धातुः एक एव वर्तते, भूधातुः। तस्यैव धातोः वक्ष्यमाणाः तेते अर्थाः सन्ति। तेषां अर्थानां द्योतकः तत्र प्रयुक्तः उपसर्गो भवति। यथा प्रभवति इत्यत्र भूधातोः अर्थः अस्ति प्रभवत्वं, प्रकाशः, उत्पत्तिः, शक्तिर्वा। हिमालयात् गंगा प्रभवति। प्रभवति अर्थात प्रकाशते। तत्र प्रकाशनम भूधातोरेव अर्थः। तस्यैव अर्थस्य द्योतकः अस्ति प्र इति उपसर्गः। एवमेव पराभवति इत्यत्र परा इति उपसर्ग पूर्वकस्य भूधातोः अर्थः भवति पराजय, पराजयते। पराभवति अर्थात पराजयते। तो पराजयः अर्थः
भूधातोः एव अस्ति तस्य अर्थस्य विलक्षणस्य द्योतकः अस्ति परा इति उपसर्गः। एवं संभवति संभावनायाः अर्थस्य द्योतकः सम इति उपसर्गः। अनुभवति अनुभूतेः अर्थस्य द्योतकः अनु इति उपसर्गः। अभिभवति अभिभवः तिरस्कारः तस्य अर्थस्य द्योतकः अस्ति अभि इति उपसर्गः। उद्भवति उत्पत्तिः तस्य अर्थस्य द्योतकः उद इति उपसर्गः। परिभवति तिरस्करोति परिभावस्तिरस्क्रिया अत्र तिरस्कारस्य अर्थस्य द्योतकः अस्ति परि इति उपसर्गः। अनादरः परिभवः परिभावस्तिरस्क्रिया अनादरस्य अर्थस्य द्योतकः अस्ति परि इति उपसर्गः। अर्थाः सन्ति ते सर्वेपि धातोः एव किन्तु कुत्र तस्य धातोः कः अर्थः अस्ति इत्यस्य अर्थस्य ज्ञापको भवति प्रयुक्तः उपसर्गः। विलक्षणार्थावगते उक्तं च भर्तृहरिणैव उक्तं किमुक्तं उपसर्गेण धात्वर्थो बलादन्यत्र नीयते प्रहाराहार संहार विहार परिहारवत्। धात्वर्थः उपसर्गेण उपसर्गवशात् बलात् बलपूर्वकम् अन्यत्र अन्यस्मिन् अर्थे नीयते प्राप्यते। धातोः यः अर्थः धातुपाठे निर्दिष्टः तम् अर्थं विहाय अन्यस्मिन् अर्थे धातोः निवेशनं भवति उपसर्गेण उपसर्ग माध्यमेन। यथा उदाहरण पूर्वकं तत्र भवद्भिः ग्रंथकारैः भर्तृहरिभिः उक्तं यथा ह्री धातुः हरणे वर्तते हरणे किन्तु तस्यैव ह्री धातोः प्र उपसर्ग योगे अर्थो भवति प्रहारः प्रहरणं कषादिभिः दण्डादिभिः आघातः प्रहारः भवति ताडनं दण्डेन ताडनं प्रहारः। आहारः तस्यैव ह्री धातोः आङ् पूर्वकस्य अर्थो भवति आहारः भोजनं। संहारः संपूर्वकस्य ह्रियः अर्थो भवति विनाशः संहारः विनाशः। विहारः विपूर्वकस्य ह्री धातोः अर्थो भवति विहरणं क्रीडा। एवं परिहारः परिपूर्वकस्य ह्री धातोः अर्थः भवति परिहरणं परित्यजनं परित्यागः परिहरति अर्थात त्यजति। धातुः स एव तस्यैव अर्थाः सन्ति सर्वेपि तेषां तेषाम् अर्थानां द्योतकाः ते ते उपसर्गाः भवन्ति प्र इत्यादयः। एवं प्रकारेण भू धातोः प्रक्रिया अत्र सर्वापि संपूर्णा। अत्रैव पाठस्य विरामो विधेयः। अग्रे एतद्धातोः प्रक्रिया प्रारप्स्यते अग्रिमे पाठे। ओम शान्तिः शान्तिः।